दुबो राख्नु अथवा फुल राख्नु, यो तरल पदार्थमा हात चोबियो भने त्यो ठुलो भयो फुल, त्यसले धेरै लिन्छ। सानो राख्नु हो, त्यसले थोरै लिन्छ है। हो, त्यसरी राखेपछि हामीले चाहिँ तरल पदार्थमा हात नडुबाइसकेपछि सफा हुन्छ। यहाँ राख्नु हो, त्यो फुत्त त्यहीँबाट। अम पृथिव्याः सहस्राग्नि परीक्षा मङ्गिर छेमङ्नि एउटा सिक्का पैसा पनि चढाउनु। अम सत छेमङ्नि परीक्षा छत्परीक्षामः। अब चाहिँ त्यसरी नै हेर यहाँ पूजा गर्नु पर्यो। अब एउटा पहिला कुसोको टुक्रो, सुरुमा हामीले विधि विधान छोड्नुहुन्न है। पहिला कुसोको टुक्रो, त्यसपछि अक्षता चढाउनु, चन्दन चढाउनु, जौतिल चढाउनु, लाभा चढाउनु, फुल चढाउनु है, एकुण्ठ चढाउनु। हरि ओम अग्निश्च सन्नति ते मे सन्नमतामद वायुश्चान्तरिक्षञ्च सन्नति ते मे सन्नमतामद आपश्च वरुणश्च सन्नति ते मे सन्नमतामद सप्तसगो अष्टमी सनो भूत साधनी संज्ञा नमस्तु ते मुना। ओम एउटा फुल चढाउनु, लाभा चढाउनु, अनि यो अर्घ चढाउनु दुबोले, पञ्चामृत चढाउनु, हेरियो दुबोले फुलले है। सफा गर्नुपर्छ। हामीले काम गर्दाखेरि जति सफा काम गर्यो त्यति राम्रो हुन्छ है। धेरै चढाउनु लाभा। हरि ओम वायु जेति सहस्रिणो रथास्ते विरागै नियुत्वान् सोऽपि। ओम वायवे पश्चिमाय नमो नमः। आवाहनम् आसनं पाद्यम् अर्घ्यम् आत्मनीयं पुनरात्मनीयं गन्धाक्षतपुष्पाणि समर्पयामि। नमस्करोमि, पूजयामि, पूजितोषि क्षमस्व। ओम जयाय नमः, विजयाय नमः, सुशीलाय नमः, पुण्यशीलाय नमः। अब चाहिँ उत्तरतिर त्यहीँबाट हो है, त्यहीँबाट छर्किने हो है त्यसरी। अब हो त्यहाँ कुसोको टुक्रो छर्किनु। हुन्छ हुन्छ हुन्छ। उहाँ कसरी पुग्नुहुन्छ त नि तपाईँले? कुसोको टुक्रो राख्नु। हो उता अलि उता पुऱ्याउनु न, यो पटाउनु न, कटेन के। हो बल्ल कट्नु। अक्षता पनि त्यसरी नै हजुरले चढाउनु, त्यसमा कुसोको टुक्रो चढाउनु तपाईँले। ल बास, अब पहिला कुसोको टुक्रो चढाउनु यहाँ। हम वायुरलिनमृत भस्मान्तको शरीरम कृते स्मर क्लिबे स्मर कृतको स्मर। ओम वायवे नमो नमः। ओम आवाहनम आसनं पाद्यम अर्घ्यम आत्मनीयं पुनरात्मनीयं गन्धाक्षतपुष्पाणि समर्पयामि। नमस्करोमि, पूजयामि, पूजितोषि क्षमस्व। ओम निरितये नमो नमः। गया नशिरावधूति सदावृतः सखा गया षष्ट्यावृतः वायव्य त्यो भयो नि है। नमस्करोमि, पूजयामि, पूजितोषि क्षमस्व। अब एरिया ईशान्य कोणमा। ओम ईशावास्यमिदं सर्वं यत्किञ्च गौजगत्यालगत्तेन तेन भुञ्जित भागृता कस्य स्विद्धनम्। ओम जग्या राम्रो देखिन्छ लाभाले चारैतिर। अब यहाँ होइन होइन, पाउनु है पाउनु है, यो कपडाले गर्दा तपाईँले नदेख्नु भएको। छोड्नु त। भौरेसी भूमिरेसी तितिरेसी विश्वदाया विश्वसी भुवनेसी धात्री पृथ्वीन्द्र पृथ्वीन्द्र गोमा पृथ्वीमा आएकोसी त्यही दुइटै कलशको टपरीलाई छोइदिनु। त्यही छ धान चामल। धान्यमसि दिनुये देवान् प्राणाय त्व दानाय त्व व्यानाय त्व दीर्घामनु प्रसिद्धिमाय के धान देवो वः सविता हिरण्यपाणिः प्रतिगृह्णातु छिद्रेण पाणिना च त्व महीना पयोसी। अब दुईटा कलश हात निकाल्नु बाहिर, निकाल्नु बाहिर। त्व विशान्त्विन्दवः पुनरुर्जानि भक्तान सहस्रं चोरुदारा पयस्पति पुनर्वा विचताद्रै खोइ। अब एकुण्ठ कुशको टुक्रो राखिदिनु त्यही कलशको मुखभित्र। ओम पवित्रेस्तो वैष्णव्यो सवितृभः प्रसमोत्पन्नाम स्त्रीरेण पवित्रेण सूर्यश्रेष्ठे पवित्रपते पवित्रपूतसेत कामः पुनेत छिकेयम्। त्यो पानी चढाइदिनु दुईटै कलशमा। पृथिव्यारातिर्देवेत्वान्तरिक्षे त्वा पृथिवी त्वा सुन्नन्ता लोकाः पितृगदनाः पितृगदनमसि। ओम त्यो जौ पनि चढाउनु, दुबो चढाउनु। ओम काण्डात् काण्डात् प्ररोहन्ति वर्गः वर्गेश्वरी एवानो दुर्वे प्रथम सहस्रेण शतेन च। त्यहाँ भएका पातहरूलाई छोइदिनु। ओम अश्वत्थी त्यहाँ पात राखेको छ नि, अश्वत्थी छोइदिनु। ओम प्रजापतेन तुदेतानन्यो विश्वारोपाणि भरिता बभूव यत्कामास्तेजो मस्तनो अस्तु भएको श्यामपतयोरैणाम। ल भयो, अब त्यो कपडा नि छोइदिनु। ओम बृहस्पति अति अर्जो हरियादि माथिकै सेतो त्यो चामल लिनु टपरीको, त्यही कलशमाथि राखिदिनु। हजुर, अब फुल लिएर हात जोड्नु, एउटा दक्षिणा र फुल लिएर हात जोड्नु न हात। मूले तस्थितो ब्रह्मा मध्यमात्रे गणास्मृता कुक्षौतो सागरा सप्त सप्तद्वीप वसुन्धरा ऋग्वेदो यजुर्वेद सामवेदो पितर्वणा अंगैश्च सहिता सर्वे कलशन्तु समाश्रिता। ओम देवदानव संवादे मध्यमानि महोदोत्पन्न सीता कुंभ विद्युतो विष्णुना स्वयं तत्त्वे सर्वतीर्थानि देवा सर्वतो स्थिता। त्वयि तिष्ठन्ति भूतानि त्वयि प्राणा प्रतिष्ठिता शिव स्वयं त्वमेवासि विष्णुस्त्वं च प्रजापति आदित्या वसवो रुद्रा विश्वे देवस्य वैत्रिका त्वयि तिष्ठन्ति सर्वेऽपि यथा कामा फलप्रदा तत्प्रसादि मे किं कर्तुमिह तद्भव सान्निध्यं कुरु देवेश प्रसन्नो भव सर्वदा। ओम कलशस्थ वरुणदेवाय नमो नमः। ओम शान्ति कलशाय नमो नमः। चढाइदिनु एक कुण्डा गरेर दुईटैमा मिलाइ मिलाइ है। नमस्ते गज्जलसायिने नमस्ते केशवानन्त वासुदेव नमोस्तुते। वासनात् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोस्तुते। शुभं भवतु कल्याणम् आरोग्यं सुखसम्पदं मम ज्ञानप्रकाशाय दीपज्योतिर्नमस्ते। एउटा फलफुल पनि चढाइदिनु। बोधिपत्वं ब्रह्मरूप। आज लसुन प्याज प्रयोग नगर्नु है सकेछ भन्नु त भित्र गएर लसुन ससुन प्रयोग गर्नु नभन्नु आज। टमाटर सब प्रयोग गर्नु, लसुन प्याज प्रयोग नगर्नु है हजुर भाइ। ल सुन्नु पुर्याउन सकिन्छ है। त्यो मन भनेकै फुल हो है, होइन त? लसुन प्याज भित्र नहाल्नु है। ओम नमः कमलनाभाय नमस्ते जलसायिने नमस्ते केशवानन्द वासुदेव नमोस्तुते। वासनात् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोस्तुते। शुभं भवतु कल्याणम् आरोग्यं सुखसम्पदां मम ज्ञानप्रकाशाय दीपज्योतिर्नमोस्तुते। ओम कर्म साक्षिणे श्री दीपनारायणाय नमो नमः। ल चढाइदिनु दीपनारायणलाई। हजुर गुरुबा माथिका बनाउनु पर्यो कि यहाँ छ गोबर। फुल लिनु न। विश्वे देवासी अमादयन्तामो प्रतिष्ठा। अब चाहिँ हरिओम तत्सत् हरिओम तत्सत् ओम विष्णु ओम विष्णु ओम विष्णु। अद्य देशकालादीन संकीर्त्य अद्य अवशिष्ट गोत्रोत्पन्नस्य के नाम तपाईँको हजुर? हुमाया नाम मध्य मम गृहे श्रुति स्मृति पुराणोक्त फलप्राप्त्यर्थं तदनन्तर्गत मम पूर्वोक्त कर्मणि निर्विघ्नं परिसमाप्त्यर्थं रिद्धि सिद्धि सहित भगवतो गणेशस्य यथा मिलितो उपचारेण पूजनं करिष्ये। कुसुम छोडिदिनु। शुक्र लिनु तपाईँले लिनुभयो। ओम इन्द्रायति प्रजापति ऋषि तिष्ठु छन्द इन्द्रो देवता आज्य होमे विनियोग छोडिदिनु। ओम इन्द्राय स्वाहा। प्रोक्ष भएन पुगेन कि घिउ नै चुहिएन। ओम इन्द्राय स्वाहा। प्रोक्षणी मात्रै प्रक्षिपे फेरि कुसुम लिनु। ओम अग्नयति प्रजापति ऋषि तिष्ठु छन्द अग्निदेवता आज्य होमे विनियोग छोडिदिनु। ओम अग्नय स्वाहा। प्रोक्षणी मात्रै प्रक्षिपे फेरि कुसुम लिनु। ओम सोमायति प्रजापति ऋषि तिष्ठु छन्द सोमो देवता आज्य होमे विनियोग छोडिदिनु। ओम सोमाय स्वाहा। प्रोक्षणी पात्रे प्रक्षिपे फेरि कुसुम लिनु। भूर्भुवस्वरिति महाव्यर्तिना प्रजापति ऋषि अग्निवायु सूर्य देवता अग्न्याधाने विनियोग छोडिदिनु। ओम भू स्वाहा इदं अग्नये नमः। प्रोक्षणी पात्रे प्रक्षिपे पहनु है कुसुम नलिनु। ओम भुव स्वाहा इदं वायवे नमः। प्रोक्षणी पात्रे प्रक्षिपे। ओम स्व स्वाहा इदं सूर्याय नमः। प्रोक्षणी पात्रे प्रक्षिपे फेरि कुसुम लिनु। धनु अग्नयति वामदेव ऋषि अग्निवर्णो देवते कृष्णचन्द्र प्रायश्चित्त आज्य विनियोग छोडिदिनु। धनु अग्निवर्णस्य विद्वान देवस्य हेडो अभयशिष्ट ए चित्र स्वस्तानु विश्वेदेकाकुशि प्रमुद्यस्म स्वाहा। प्रोक्षणी पात्रे प्रक्षिपे फेरि कुसुम लिनु। सतन्नो अग्नि इत्यस्य वामदेव ऋषि कृष्णचन्द्र अग्निवर्णो देवते आज्य होमे विनियोग छोडिदिनु। सतत अग्नि निष्ठ अस्य औक्षविष्ट अयक्षनो वर्णको रणाडो बिमिलिकको स्वमो स्वाहा। अग्निवर्णाभ्यां नमः। फेरि कुसुम लिनु। ओम जेते सतमित्यस्य क्या अरे जेते सतमित्यस्य विष्णु विश्वदेव मरुस्वर्ग मन्त्र देवता सर्वप्रायश्चित्त आज्य विनियोग छोडिदिनु। जेते सतमरणं जे सहस्रं जेनिया पाशालितवान्त तेवेन अतिसंत तद्विष्णु विश्वदेव मरुस्वर्ग स्वाहा। प्रोक्षणी पात्रे प्रक्षिपे फेरि कुसुम लिनु। उदुतममिति शून्यस्य ऋषि वरुण देवता पाषाण मोचने विनियोग छोडिदिनु। ओम उत्तम वरुण पाशविमते तथा वर्ते निवेशयन्नमृतं मर्त्याञ्च हिरण्य एन सवितारथेन देवो जाति भुवनानि पश्यन्। ओम गणेश्वर्याय स्वाहा। ल अन्त यो दिनु इमान् देवा असपत्नको सुभध्वं महते क्षेत्राय महति। ज्येष्ठाय महते दानराजा इन्द्रसेन्द्रियाय इममुखे पुत्रमुखे पुत्र राजा सोमाय नमः स्वाहा। ओम अग्निमूर्धादिवः कगुपतिः पृथिव्यायम् अपागो रेतागोसि। ओम भौमाय नमः स्वाहा। हरे ओम आचार्य बुधुस्वाग्नि प्रतिजाग्रे त्वामिष्टापूर्ते सकोश्रिते सामयञ्च अस्मिन् सदस्ति अत्युत्तरस्मिन् विश्वे देवाजमानसीदत। ओम पूजाय नमः स्वाहा। हरि ओम प्रियस्ते अति अर्जु हर्यादि प्रतिवादि कर्तुमतिरेकु जदीर्यच्छवसरित प्रदातुस्वाद्रवडते चित्रम् उपयामग्रे दोषि बृहस्पतये त्वैगते ज्योतिर्बृहस्पतये त्वा। ओम ब्रीं बृहस्पतये नमः। ओम क्यारे अन्नात् परिसृतो रसं ब्राह्मणाभिर्वत्संपयः सोमं प्रजापतिरितेन सत्यमिन्द्रियं विपानगो सुप्रमन्दसायन्द्रसेन्द्रियमिदं पयोमृतं मधु। ओम सुम शुक्राय नमः स्वाहा। सन्नो देवी रविष्टे आपो भवन्तु पीतये संजो रविश्रवन्तु नः। ओम सं शनिश्चराय नमः स्वाहा। ओम कयानस्त्रा गोदूति दुगुहोइ आवृता। ओम राम राहावे नमः स्वाहा। ओम केतुं केतवे कुस्याउ ओम भयो। ओम चन्द्रमा ओम किम केतवे अब एउटा सुनाएर आएर पो बाल्नुपर्छ। ओम किम केतवे नमः स्वाहा। हरि ओम ब्रह्मकमलजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव विश्वराय नमः स्वाहा। त्रिपुण्डितोदकस्पर्श। ओम ज्ञाने यसो के ओम उमाय नमः स्वाहा। स्वाहा। ओम ओम ब्रह्मणे नमः स्वाहा। ओम त्राता रविन्द्र विचारविन्द्र हरि ओम इन्द्राय नमः स्वाहा। ओम यमाय त्वमखाय तत्सुरिस्त्वत्वसे अर्चिरे शिक्षोत्रिसितपसि ओम यमाय नमः स्वाहा। त्रिपुण्डितोदकस्पर्श। ओम कारिगिरि समुद्रसिद्धाचित्या उन्नयामि समापो अधिरकोता समो खदि विरोखदि ओम कालाय नमः स्वाहा। त्रिपुण्डितोदकस्पर्श। ओम इन्दानास्त्वासतको युमादिमन्तको सविधिमयि वैस्वन्त वैस्कृतको शाश्वन्त संस्कृतम् अग्नेतम् मनमदासो अदाभ्यम् चित्रावसो सुस्ते पारमस्य ओम चित्रगुप्ताय नमः स्वाहा। ओम अग्निदूतं पुरोदते अभिवाम प्रोवे देव आसादयाय चित्रगुप्ताय नमः स्वाहा। त्रिपुण्डितोदकस्पर्श। ओम ओम अग्नये नमः स्वाहा। अपसग्ने सर्वदृष्टे गर्भसन्ताय श्री पुनः ओम अग्नये नमः स्वाहा। ओम शिवना पृथिवी नमो वानिशरा निवेशने साना सर्वसर्वदाः ओम भूम्यै नमः स्वाहा। ओम ज्ञान प्रजापति नतते चालिन्य विश्वारूपाय प्रतापो तन्नो अस्तु वेगस्यामुतरेण ओम प्रजापतये नमः स्वाहा। जातरमिन्द्रो विचारमिन्द्रको हव्यावे सो सुरवे भयामि शुक्रं पुरोहितमिन्द्र सुष्णो धातिन्द्रो ओम इन्द्राय नमः स्वाहा। ओम आतिरापुखाय घर्मादिक् ओम इन्द्राण्यै नमः स्वाहा। ओम नमस्ते सर्पेभ्यो जे के च पृथिवी मनोजे अंतरिक्षे जे दिवि तेभ्यः सर्पेभ्यो नमः। ओम सर्पेभ्यो नमः स्वाहा। हरि ओम त्रातारविन्दमवितारविन्द्र गो हवे हवे सो गो सुरविन्दम हयामि शुक्रं पुरोहितमिन्द्र गो सुष्णो भगवादात्मिन्द्रः ओम इन्द्राय नमः स्वाहा। अग्निदूतं पुरोदते अभिवाम ब्रुवे देवमासादि ओम अग्नये नमः स्वाहा। यमाय त्वमखाय त्वसूर्यस्त्वात्मसि अर्चिरसि ज्योतिरसि तपोसि ओम यमाय नमः स्वाहा। त्रिपुण्डितोदकस्पर्श। ओम कयानस्त्रागोदूति श्राविदास ओम सोमो धेनुगो सोमो अर्वन्तवासगो सोमो वीरन्तवन्यददाति साधन्यं श्रवणं शिवेयो शास्त्रे ओम सोमाय नमः स्वाहा। तमेशानन्दवदतुपस्पतिं ओम एव यं भूकामोदथापे सावरिक्षतापायरुतका सुस्तये ओम ईशानाय नमः स्वाहा। त्रिपुण्डितोदकस्पर्श। ओम क्यारे ब्रह्मज्ञान प्रथमा प्रस्तादे श्रीमत् सुचोबेनाव शुभ क्यारे श्रीनाव समुन्या ओम ब्रह्मणे नमः स्वाहा। ओम सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् सर्वोमेघो सर्वसुखातिसाङ्गुलम् ओम अनन्ताय नमः स्वाहा। सुखावती वसनाय परमणा ओम इत्यादि भगवाय नमः स्वाहा। आग्नेय रसावर्तमानो निवेशय नमृतं मर्त्यं हिरण्येन सविता रथेन देवो जातो वनानि। ओम विनायकाय नमः स्वाहा। ओम ओम रुद्राय नमः स्वाहा। चन्दनं लेपयामि। ओम अर्काय नमः स्वाहा। वनस्पति बिडबंगो युग स्वाहा। घृतफलानि समर्पयामि। अनया पूजया सार्वजनिक द्रवदक्षिणां त्यहाँ पनि भेटी चढाइदिनु। ओम हिरण्यगर्भः समवर्ताग्रे भूतस्य जातपत्रिका सदाध्यार प्रतिमुद्यापदेम कस्मै देवाय हविषा विधेम समर्पयामि। प्रार्थयामि। खुल्लिनु। ओम ब्रह्माणि कमलेन्दु सौम्यवदन माहेश्वरी नीलया कौमारी रिपुदर्पणासन चक्रायुधा वैष्णवी वाराही घनघोर घर घर मुखे चन्द्रिं च वज्रायुधा चामुण्डा गणनाथ रुद्रसहित रक्षन्तु नो मातरः। मन्त्रपुष्पाञ्जलिं समर्पयामि। नमः। ओम फेरि पुष्पाञ्जलि बोलिनु। ओम इदं विष्णु विचक्रमे ते धानिदते पदम समोरस पाम श्री स्वाहा विष्णवे नमः। पूजां गृहपाद्यं जलगछिटाओं पादयोर्पाद्यं समर्पयामि। हस्तयोर अर्घ्यं अर्घ्यं मुखे आचमनं समर्पयामि। धूपदीपान्ते त्यहाँ चढाइदिनु। त्यो दुनु छैन, दुनु खनाइदिनु। बस हात दुनु त पहिले, हात जुठो हुन्छ। यो यहाँ राख्नु। शयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। मेघ लाभान चढाइदिनु। मेघश्यामं पीतकौशेयवासं बिभ्रतवासं कौस्तुभोद्भासिताङ्गं लवय। ओम शुभम रुद्र समर्सन्न सुप्रीतो वरदो वनमा पार्वती पतये हर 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 महादेव शम्भो। कति आवृत्ति भयो गुरु? जामे कुंगरी संतास्ते विवृतवे शिवागिरि तथा कोसे हे पुरकं जगत् शिवेन वत् सात्वागिरि साक्षावदावसि यथा न सर्वे जगदेक सुकोसमना सत्ता अद्यवोचितिवत्ता प्रथमोदैव्य विकाकायो सर्वान्नमयो सर्वां सुदासुदान्यो दराचिः पराशुभासो स्थापो अरुणो सोमगो सुमङ्गलः जय जैन गोरुद्रा अभिसंदिक्षिताः सहस्रसो वैकाग्रेणै महेशो जो वसर्पति नीलग्रीवो विलोहिता उदयन गोपाद चन्दन सरुदा च सहस्रोप्रियाग्नः नमस्तु नीलग्रीवाय सहस्राक्षाय निवृत्तयातो जयस्त्वानो अन्तेभ्यो करं नमः प्रभुतदानो राज्ञ्यामजस्तेऽस्तिगवः भगवो विचन्दनो कवर्दिनो विशल्यो बाणवां हुतानि सन्निश्चयायकवावृष्टिकगतिः जाते त्रिपृष्ठमस्ते बभूवते रो तयास्मन् विशुद्धस्य महेश्वरः परिपिता प्रत्येतमुने नमो गणपतये नमो बाहुलसाव्याधीनेनापतये नमो नमो वंशे जगतापतये नमो नमो रुद्राय तथाय क्षेत्राणापतये नमो नमो श्रुताय हन्तेवनानापतये नमो नमो रोहिताय पतये नमो भूतेवनापतये विद्यापतये नमो मन्त्रिणे वाणिजाय कक्षाणापतये नमो चिर्गोगाय ग्रन्थैतिपतीनापतये नमो नमः कृष्णाय ते धावतिस्पृनापतये नमो नमः सोमाने व्याधिना व्याधिनीनापतये नमो नमो निकङ्गणे कुवासिनापतये नमो चिरवे पंचराय रण्यानापतये नमो पंचदेववृन्दानापतये नमो नमः नमो श्रीगणे गिरिचराय कुलुञ्चानापतये नमो नमो एकवद्वधर्वाय नमो नमो नमः तन्वानेभ्यः प्रतिदानेभ्यः नमो नमो नमः आचर्यभ्यः नमो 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 विश्वेभ्यः नमो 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 समुद्रजाग्रभ्यः नमो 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 शयनेभ्यः आसनेभ्यः नमो नमो तिष्ठद्भ्यः लाभद्भ्यः नमो नमो नमः नमः सवाभ्यः समवद्भ्यः नमो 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 स्वर्भ्यः समुद्रेभ्यः नमो नमो नमः आभ्यः नमो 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 उगलाभ्यः नमो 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 गणेभ्यो गणपतिभ्यः नमो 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 प्रातेभ्यो प्रातपतिभ्यः नमो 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 कृष्णभ्यो कृष्णपतिभ्यः नमो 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 वीरभ्यो विश्वेभ्यो नमो नमो सेनाभ्यः सेनानीभ्यः नमो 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 राजभ्यो अर्थिभ्यः नमो नमो क्षेत्रेभ्यो क्षेत्रेभ्यो हेत्रेभ्यो नमो नमो मातृभ्यो आरोग्यभ्यो नमो नमो श्रुत्याज पथ्याज नमः काट्याज दिव्याज कुल्याज नमः नादियाज वसंताज नमः कुप्याज वाट्याज नमः मिथ्याज तप्याज नमः मेघ्याज विद्याज नमः वार्क्याज वार्क्याज नमः वाद्याज नमः वातवाज वातवाज नमः सोमाय च रुद्राय च नमः स्थावराय च अरुणाय च नमः संगवे च पुष्पताय च नमः ग्राय भीमाय च नमः ग्रेवदाय च द्रेवदाय च नमः अन्त्रे च अनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च महेश्वराय च रुद्राय च नमः पार्थिवाय च नमः प्रद्युम्नाय च उत्तराय च नमः तीर्थाय च कुल्याय च नमः सुभ्याय च नमः सुगताय प्रणोदाय च नमः केकोशिलाय चक्षणाय नमः कवर्दिने च कुलस्थाय च नमः हिरण्याय च प्रपद्याय नमः भद्राय च गोष्ठाय नमः तालुकाय च केशाय च नमः हृदयाय च विक्म्याय च नमः काट्याय च गोरेष्ठाय च नमः शुचकाय च हर्त्याय च नमः पाकशभैरवस्याय च नमः लोप्याय च नमः उर्व्याय सुर्व्याय च नमः पर्णाय च पर्णस्थाय च नमः उत्कुर्माणाय च विघ्नते च नमः अग्निर् च परिषदे च नमः एकदेभ्यो संस्कृतविश्रम नमः अग्निगुरुभ्यो देवानागुरुदेभ्यो नमो विष्णुतेभ्यो नमो अनिरतेभ्यो त्राभ्यो किंचन भवतैवारुद्राय नमः शुद्धिरापरब्राह्मयवती तथा सप्तपदे विश्वमृष्टग्रामे शून्यनाथ ब्रह्म जातेर् शिवा स्वाहा वेगजी शिवा ऋषि वेगजी ध्यानो प्रणिदिवसे वर्णो ऋषि त्रिवृत्तिगायो अवस्थिना भूमि विष्णु गायत्री विडो समस्वतो शिवो आसमना भव परमे वृक्षाय विनायक धर्मसाना त्रिविना गंभीरदागै बेगरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगो एतेन्युष्मन्युपन्तिताः सहस्राणि सहस्रशोभावस्तवे तया तासानि शान भगवः पराचीन मुखाकृति असंख्याता सहस्राणि च रुद्राधिपम्यं तेखागो सहस्रयोजने वदन्वानि त्रिवसि अस्मिन् मध्यणवेन्तरिक्षे भवादि तेखागो सहस्रयोजने वदन्वानि त्रिवसि नीलग्रीवास्तिकण्ठादिवगोरुद्राविश्रिताः तेखागो सहस्रयोजने वदन्वानि त्रिवसि नीलग्रीवास्तिकण्ठा सर्वादाः शिवचराः तेखागो सहस्रयोजने वदन्वानि त्रिवसि जे वृक्षे गोसपिञ्जरा नीलग्रीवा विलोहिताः तेखागो सहस्रयोजने वदन्वानि त्रिवसि जे भूतानामधिपतयो विशिखासः कवर्दिनः तेखागो सहस्रयोजने वदन्वानि त्रिवसि जे पदापत्रेक्षैर्वृता आयुधा तेखागो सहस्रयोजने वदन्वानि त्रिवसि जे तीर्थानि प्रचुरकास्तानि कङ्गणाः तेखागो सहस्रयोजने वदन्वानि त्रिवसि जेन्नेको विद्यन्ति जनान्न तेखागो सहस्रयोजने वदन्वानि त्रिवसि जय तावन्त सूयागो समुद्राभित्रे तेखागो सहस्रयोजने वदन्वानि त्रिवसि नमस्तु रुद्रेभ्यो जय दिवि जय खाम्बरे कमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचिर दशोत्तेचिर दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो पन्तु तेन मृणयन्तु ते चन्तु मोचसनो दुष्टितमेकान्तं वेद्मः नमोऽस्तु रुद्रेभ्यो जयन्तरिक्षे जय खाम्बातैकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचिर दशोत्तेचिर दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो पन्तु तेन मृणयन्तु ते चन्तु मोचसनो दुष्टितमेकान्तं वेद्मः नमोऽस्तु रुद्रेभ्यो जय पृथिव्यां जय खामन्नमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचिर दशोत्तेचिर दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो पन्तु तेन मृणयन्तु ते चन्तु मोचसनो दुष्टितमेकान्तं वेद्मः। हरि ओम नमस्ते रुद्रमन्यभूतो दैकवे नमः बाहुभ्यामतु ते नमः ज्याते रुद्रशिवा तनोरघोरा पापकाशिनी तयान सर्वासन्दमया गिरिसन्ताब्जाकसे जामि कुङ्गिरिसन्ताते विर्गतवे शिवाङ्गिरिततां कुरुमाय कोशे पुरगन्धगन्धा शिवेन वत्सात्वा गिरिसाच्छावदावसि यथा नः सर्वे जगदैक्षुभो सुमना सत्ता अद्य वोचति दिवक्ता प्रथमो दैव्यो विकाकायो सर्वान्तमयं सर्वांसदात्तान्योदराजिः पराशुभा सहस्राब्रो अरुणोतमो सुमङ्गलः जे चैर्गो रुद्राभितो दिक्षिताः सहस्रशो वैकाग्रेण इमय शोजो वसर्पति नीलग्रीवो विलोहितः। उतैनुगोपादृशन्नदृशन्नुदार्जः सहस्रोमणियातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अतो जयस्वानो अन्त्यभ्यो करन्नमः प्रमुचरणोर्राज्ञामजास्ति हस्तैकवः पराता भगवो मम विचन्दनोकप्रतिरविशल्य बाणभावता निशनिश्चयकवाविष्णुगङ्गति जाति हेतिर्मृष्टमास्ते भगवते धनु तयास्मान् विश्वदृष्टमयक्ष्मया परिपूजा परिते धन्वनो हेतिर्स्वान् मृत्युविष्टात् अवतत सहस्राक्षते निश्चित काशिको नाशुमना भव नमस्ताय वाभ्यावतते नमो भाव्यन्तो धन्मे मानव मातो मानव अर्घं मानव छन्दो मानव क्षितम मानवपदे पितरं मोतमातरं मानव प्रियास्तान् औररेरिका मानस्तो केतरे मानाय किमानो गोमानः स्वीकुरेरिका मानो वीरान् द्रवामिनो वज्रे एकमन्तास्रमित्वा हरि ओम एकतेर्द्रवागा सहस्रदम्बिके तन्दुस्वायकतेर्द्रवागा क्षितेपसो अवरुद्रमधिवचव देवन्द्रमकम्मादितानो वश्यकर्तानो श्रेयस्कर्तानो व्यवसायात्मा नमस्तेर्द्रवण्यभूतोतैकवे नमः बाहुभ्यामुखवे नमः जातेर्दृशिवातनो रघोरा पापकाशिनी तयान सर्वासन्तमया गिरिसन्तानि नतं विदास्याय वाजनादिकुमकमन्तरं बहुवानीयारेण पार्वत्या जल्पयताशीर्वादसाधनन्ति विश्वकर्मायन्ते तृतीया पिता मे शिव तम शिवो नः सुमना भव परमे विचाय धनिदाय सहस्राणि सहस्रशोभावस्तवेतयः तासामीशानो भगवः पराचीना मुखाकृति असङ्ख्याता सहस्राणि ते रुद्रादिभूम्यां तेखागो सहस्रयोजने वदनवाणि धर्मसि ओम मा भयगो सोमवृते तमस्तनको वृतः प्रजावन्तः सचेमयि एकते रुद्रभागः सहस्रसंविगयन्तं स्वाहा रुद्रभागः कुष्टे वसोः अवरुद्रमधिवचवदेवन्त्यम्बकम्माजितानो वश्यकृतानो आश्रयकृतानो व्यवसायात् वेगसमसि वेगजङ्गमे पुरुषाय वेगसम्मा सुखं मेखाय मेखै त्र्यम्बकं जदामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जदामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव वन्दनान् दितो मुक्षीयमामुतः एतते रुद्रा वसन्तेन परमजवतो देहे अवततु धन्वा विराकावशकृतिवासा अयगो सन्तः शिवो देहे त्रायकं जमदग्नेः कश्यपस्य त्रायकं जते वेगोत्रायकं तन्नो अस्तु त्रायकं शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहि कोशिः निवर्तयाम्यायुखेनाद्या या प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ ईश्वरो वरदो नित्यं वृषगामि त्रिशूलदृक् त्रिनेत्रो दक्षमथनो रुद्रशान्तिं ददातु माम् ॐ शुभं रुद्र सुप्रसन्न सुवीर्तो भरतो भव नमः पार्वतीपतये हर महादेव शम्भो। पञ्चामृत एउटा कुनामा राखेर यहाँ छ कुना कि छैन होला भित्र अलिकति ल ल भयो ल जानु छ कि नै छ यहाँ छ भने यहाँ ल्याउनु त पछि काम लाग्छ फेरि। गुरुबा भनिदिनु त दुध कहाँ चढाउने होइन होइन चढाइदिने बास यो होइन मामा ल्याउनु केही फरक पर्दैन यहाँ ल्याउनु। शेषानो जगन्नेनातिरोहति तावानस्मै मातो जायां चतुर्गा पादोस्य विश्वाभूतानि त्रिपादस्याकृतदेवे त्रिपादं तवदैपुरुषः पादोऽस्याभवत् ततो विभक्षरामशासनानसने अवे ततो विराडदायत विराजो अधिप्रमुखः सदा तो अतिरिक्तपश्चातो विवतो पुनः तस्मात् संवृतं प्रकदाचामापसोता चक्रे वायव्या नारण्याग्राम्याश्च ते तस्मात् सर्वोत्तरे सह सावाणि जनिवे तस्मात् तस्मात् जायत तस्मात् स्वाजायत जे केचो भयात गावो जनिरे तस्मात् स्वाजाता जावयातं जनि परिगे चतुर्गम्य चौगद्या विकल्पयन् नाम किमस्या किमाहो किमो उच्चेते ब्राह्मणस्य मुखमासीद्बाहो राजन्यः ओरोतरस्य वैश्यावद्व्यागशूद्रो अजायत चन्द्रमाणो सूर्यो अजायत श्रोत्राजायत नाभ्या। आसीत् अन्तरिक्षगोषे समूर्तत पदव्यां भूमिर्दिशा तथा लोका वकल्पयन्न चत्वरुखेण अविका देवादिदेवतन् भगवत्सन्तोष्यासि दार्यक्षिप्मय सप्तस्य सन्परिते स्त्री सप्तसमितः कृताः देवादिनिरन्तर्वाणावन्तर्पुरुषं जग्नेन देवास्तानि धर्माणि कुर्वाण्या सन्नाति अनागमयमाना सतति पूर्वे साध्याः सन्ति देवाः। ओम नमो नारायणाय ओम नमो भगवते वासुदेवाय भनेर यहाँ चढाइदिनु, यहाँ राखिदिनु। यो शङ्खलाई फेरि पूजा गर्नु। तिलले फुलले लाभाले एउटा दक्षिणा चढाइ। तन्नो शङ्ख प्रचोदयात् एउटा फुल राखिदिनु, एउटा दक्षिणा राखिदिनु। तन्नो शङ्ख प्रचोदयात् आगमनार्थ देवानां गमनार्थ राक्षसां गुरुघण्टे परं नादं देवता स्थान सन्निधौ। ओम पाञ्चजन्याय शङ्खाय नमो। ओम शान्ति ब्रह्म शान्ति सर्व शान्ति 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 शान्ति। कोही बेरी हात जोडेर बसेको छ मामालाई छोड्नु रे। शान्ति शान्ति शान्ति। नमः पार्वती पते हर हर महादेव। फर्किनु फर्किनु। ओम पवित्रमसि सतधारं। आउनु आउनु बसो भयो भयो चण्डीको काम। बसो पवित्रमसि सतधारं बसो फेरि फर्किनु। बसो पवित्रमसि सहस्रधारं। लाउनु देवस्ता सविता पुनातु वशो पवित्रेण सतधारेण सुत्वा कामदुःख्या। फेरि फर्किनु। बसो पवित्रमसि सतधारं बसो पवित्रमसि सहस्रधारं। देव लाउनु फेरि भित्र छिर्नु। बस देवस्वा सविता पुनातु वशो पवित्रेण सत। यो पनि त्यही बिहान राखेको ठाउँमा राख्नु पर्यो तपाईँहरूले। देवस्वा सविता पुनातु वशो पदनाथ सूर्याय रक्षकर्णाय तस्मै शिवाय नमः शिवाय। वसिष्ठकुम्भोद्भव गौतमार्य देवाय चन्द्रार्क वैश्वानरलोचनाय तस्मै काराय नमः शिवाय। स्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगंबराय तस्मै काराय नमः शिवाय। पञ्चाक्षरमिदं पुण्यं यपटे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। रत्नैः हिमजलैः स्नानं दिव्यं वरं नानारत्नविभूषितां मृगमदाङ्कितं चन्दनं जाति चम्पकबिल्लपत्ररचितौ पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृकल्पतां क्रियताम्। सवर्णे नवरत्नखण्डरचिते पात्रे कृतं पायसं भक्षं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितां भक्त्या प्रभो स्वीकुरु। Police थापियो जाडो भयो। ओम शुभम रुद्र समर्सन्न सुप्रीतो वरदो वनमा पार्वती पतये हर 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 महादेव शम्भो। कति आवृत्ति भयो गुरु?